सप्तमोनुवाकः सप्तमोनुवाकः नमः सोमाय च रुद्राय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च नमस्ताराय नमः शम्भवे च मयो भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कुल्याय च नमस्तीर्थ्याय च कुल्याय च नमः पार्याय च वार्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लद्याय च नमः आतर्याय च लद्याय च नमः शष्प्याय च फेन्याय च नमः शष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः सिकत्याय च प्रवाह्याय च इद्मश्च मे बर्हिश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्ण्याश्च मे वेदिश्च मे धिष्ण्याश्च मे श्रुतश्च मे चमसाश्च मे श्रुतश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे अधिश्रवणे च मे उपरवा द्रोणकलशश्च मे वायव्यानि च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च मा आधवनीयश्च मा पूतभृच्च माधवनीयश्च मा अग्नि इन्द्रम् च मे हविर्धानम् च मे अग्निन्द्रम् च मे हविर्धानम् च मे गृहाश्च मे सदश्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे पुरोडाशाश्च मे पचताश्च मे अवभृथश्च मे स्वगाकारश्च मे अवभृथश्च मे स्वगाकारश्च मे श्रीसाम्बाय नमः श्रीसाम्बाय नमः इति नमके चमके इति नमके चमके अष्टमोनुवाकः।